सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। चतुर्थः श्लोकः। पञ्चाशदब्दमधुना स्ववयोर्धरूपमेकं परार्धमतिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान्। पदच्छेदः। पञ्चाशदब्दम् अधुना स्ववयोर्धरूपम् एकं परार्धम् अतिवृत्य हि वर्तते असौ तत्र अन्त्यरात्रिजनितान् कथयामि भूमन् पश्चात् दिनावतरणे च भवद्विलासान्। अन्वयः। अधुना असौ स्ववयोर्धरूपं पञ्चाशदब्दम् एकं परार्धम् अतिवृत्य वर्तते हि। हे भूमन् तत्र अन्त्यरात्रिजनितान् पश्चात् दिनावतरणे च भवद्विलासान् च कथयामि। एवं नैमित्तिकप्रलयं वर्णयित्वा ब्रह्मणः वयः निरूपयति। अधुना ब्रह्मा स्ववयोर्धरूपं पञ्चाशदब्दम् एकं परार्धम् अतिवृत्य वर्तते। अधुना सम्प्रति इदानीम् असौ ब्रह्मा स्ववयोर्धरूपं स्वस्य वयसः अर्धरूपं यस्य तत् ब्रह्मणः आयुष्कालः द्विपरार्धः द्विपरार्धलक्षणस्य वयसः अर्धं पूर्वार्धं तद्रूपं पञ्चाशदब्दम् अब्दाः संवत्सराः 50 अब्दाः संवत्सराः प्रमाणं यस्य तत् ब्रह्मणः 50 अब्दाः समाप्ताः। स्मर्तव्यं यत् ब्रह्मणः एकं दिनं चतुर्युगाणां सहस्रमिति रात्रिरपि समाना। एवं रीत्या 50 संवत्सराः समाप्ताः। 50 संवत्सरेषु कति दिनानि सन्ति? 8,000,000 दिनानि अथवा कल्पाः सन्ति। एवं 50 एकं परार्धम् अयं च संख्याविशेषः। 1 10 100 सहस्रायुत लक्ष प्रयुत कोटयः क्रमशः अर्बुदमब्जं खर्व निखर्व महापद्म शङ्कवस्तस्मात् जलधिश्चान्त्यं मध्यं परार्धमिति दशगुणोत्तराः संज्ञाः संख्यायाः स्थानानां व्यवहारार्थं कृताः पूर्वैः। अयं श्लोकः लीलावती ग्रन्थतः आचार्यैः उद्धृतः। 50 एकं परार्धम् अतिवृत्य अतिक्रम्य वर्तते। वृतुवर्तने इत्यस्मात् लट्लकारे आत्मनेपदे प्रथमपुरुष एकवचनं रूपं वर्तते हि अयं प्रसिद्धौ। ब्रह्मणः आयुः दिव्यशतसंवत्सराः। तेषु प्रथम 50 संवत्सराः समाप्ताः इत्यर्थः सरलतया। द्वितीयपरार्धस्य आदिमः वाराहः कल्पः इति प्रसिद्धः। अधुना तस्मिन् वर्तते इति भावः। भागवते तृतीये स्कन्धे 11 अध्याये उच्यते एवं विधेरहोरात्रैः कालगत्योपलक्षितैः अपक्षितमिवास्यापि परमायुर्वयः शतम्। कालगत्या उपलक्षितैः एवं विधैः अहोरात्रैः अस्य ब्रह्मणः अपि परमायुः वयशतम् अपक्षितं न्यूनम् अभवत् इव। यदर्धमायुषस्तस्य परार्धमभिधीयते पूर्वः परार्धोपक्रान्तो
हि अपरो अद्य प्रवर्तते। तस्य ब्रह्मणः आयुषः अर्धं यत् परार्धम् इति अभिधीयते। पूर्वः परार्धः अपक्रान्तः अतिक्रान्तः, अपरः अद्य अधुना प्रवर्तते। पूर्वस्य आदौ परार्धस्य ब्राह्मो नाम महानभूत्, कल्पो यत्राभवद्ब्रह्मा शब्दब्रह्मेति यं विदुः। पूर्वस्य परार्धस्य आदौ ब्राह्मः नाम महान् कल्पः अभूत्, यत्र ब्रह्मा अभवत्, यं शब्दब्रह्म इति विदुः। तस्यैव च अन्ते कल्पोऽभूत्, यं पात्ममभिचक्षते, यद् हरेर्नाभिसरस आसील्लोकसरोरुहम्। तस्य परार्धस्य एव अन्ते च कल्पः अभूत्, यं पाद्मम् अभिचक्षते, यत् हरेः नाभिसरसः लोकसरोरुहम् आसीत्। अयं तु कथितः कल्पो द्वितीयस्यापि भारत वाराह इति विख्यातो, यत्रासीत् सूकरो हरिः। अयं कल्पः तु द्वितीयस्य परार्धस्य आदौ कथितः वाराहः इति विख्यातः, यत्र हरिः सूकरः वराहः आसीत्। नारायणीये अग्रे किमुच्यते? हे भूमन्, हे कालदेशपरिच्छिन्न, भवद्विलासान् अहं कथयामि। कविः नारायणभट्टतिरिः वदति भवद्विलासान् च अहं कथयामि इति। कीदृशान् भवद्विलासान्? तत्र ब्राह्मादीनां कल्पानां मध्ये अन्त्यरात्रिजनितान्, समनन्तरम् अतीतस्य पात्मकल्पस्य अर्वाचीनायां रात्र्यां सञ्जातान् अन्त्यरात्रिजनितान् भवद्विलासान्, पश्चात् अनन्तरं दिनावतरणे च दिनारम्भे च पात्मकल्पारम्भे च जनितान्, चकारः समुच्चये, जनितान् भवद्विलासान्, भवतः भगवतः विलासान् च, भगवतः सर्गप्रलयादि सम्बन्धीनि लीलाश्च कथयामि, अहं वर्णयिष्यामि। कथ वाक्यप्रबन्धे इत्यस्मात् निजन्तात् लट्लकारे परस्मैपदे प्रथमपुरुषे एकवचनं रूपम्। अहं भवद्विलासान् स्तोतुम् आरभे। सम्प्रति ब्रह्मा द्विपरार्धलक्षणस्य स्वस्य वयसः अर्धरूपं 50 संवत्सरात्मकं परार्धम् अतिक्रम्य वर्तते। अयं च वाराहः कल्पः द्वितीयपरार्धस्य आदिमः भवति इति प्रसिद्धिः। तत्र ब्राह्मादीनां कल्पानां मध्ये समनन्तरम् अतीतस्य पात्मकल्पस्य अर्वाचीनायां रात्रौ जातान्, अथ च पात्मकल्पारम्भे जातान् भवतः सर्गप्रलयादि सम्बन्धिनः विलासान् वदिष्यामि इति सारः। 50 स्ववयोर्धरूपमेकं परार्धमतिवृत्य हि वर्तते असौ, तत्रान्त्यरात्रिजनितान् कथयामि भूमन्, पश्चाद्दिनावतरणे च भवद्विलासान्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ओं श्रीगुरुभ्यो नमः। हरिः ओं। धन्यवादः।